ममानुकोण्डे ओम कलशेषु धावति पवित्रे प्रशिक्षते उक्ते यज्ञेशोद्धते आपोवादिकं सर्वं विश्वाभूतान्यप प्राणापाप शवापो नमः सम्राटापो सर्वा देवतापो भूर्भुवस्सुरापो आयान्तो ममानुकोण्डम देवपूजार्थं च कलशोदकेन पूजा सामग्री संग नीलचल्लंడి पूजा द्रव्याన్ని संप्रोक्ष देवी संप्रोक्ष अमोर्णं जलंడి गोविंदेति सदा स्नानं गोविंदेति सदा जपं गोविंदेति सदा ध्यानं सदा श्री गोविंद कीर्तनं अपवित्र पवित्रो वा सर्वावस्थांगतोऽपि वा स्मरेत् पुनरीकाक्षं तपाक्षाभ्यन्तरशुचिः पुनरीकाक्षाय नमः నక్షత్రాలు తీసుకొని గణపతి ప్రార్థన చేసుకోండి ఓం గణానాన్వా గణపతిం వామహే కవిం కవీనాపమస్త్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్నోతిభిస్సేది సాదరం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే మధ్యే చిత్యత్యే నమః మాయాశక్త్యే నమః క్రియాశక్త్యే నమః దుందుర్గాయ నమః గంగణపతయే నమః తన్मध्ये श्वेतदीपारब्धे कल्पवृक्षस्यान्धे श्री मातंगी राजस्वामिदेवताभ्यो एवं पीठाचम समर्पयामि मल अक्षत्र पूलीस्कर अम्मवार के ध्यान చేసుకోండి गौरीमी महाशक्ति युपदे साचतिष्पदे अष्टापदे नवपदे भूषी सहस्राक्षरा परमेभ्यो वन्नो ओम सत्वनापरन्तो तद्धि रामनसावा चमकदा भद्रासखाय सक्षान् जानते भद्रेशा लक्ष्मी निहिताधिवाची श्री मातंगी राजस्वामिदेवताभ्यो नमः आवाहनं समर्पयामि ओम तामावह जातवेदो लक्ष्मीमर्वगामिनी यस्यामिरण्यं विद्येयङ्गामस्त्वं पुरुषाणहं ईशानादिमहेशरसद्ब्रह्माण्डपादोन्नतां लक्ष्म्यालङ्कृतदिव्यरत्नसिंहासने सुस्थिरे ईषद्भक्त्यतया तदीयचरणं भोजार्चनो वित्तवान् इच्छाज्ञानक्रियात्मिकासनमिदं दास्यामि तेषां भवेत् श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री मातंगी राजस्वामदेवताभ्यो नमः आचमनीयं समर्पयामि अक्षत्र क्षेत्र पट्कोण्डि ओम आप्यायस्व समेतते विश्वदस्वामवृष्णयो स्वभावाजस्य संगते क्षीरेण स्नपयामि सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः ओम दधिक्राम्नोकारशं विष्णोरस्तस्य वाजनः सर्वभिनामका कर्तृनायोगं सितार्षतो वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः कुङ्कुमांशोपरं दिव्यं सर्वदा मङ्गलप्रदं मया नीतं महादेवी तुभ्यं दास्यामि सुन्दरी इति कुङ्कुमस्नानं समर्पयामि ईश्वरेकं सर्वभूतानां तामिहोपस्पजे श्रियम् इति गन्धोदकस्नानं समर्पयामि रत्नोषिकमेभ्यो अध्वरेश सनाच्च होता नव्यच्च सच्ची पाञ्चाग्ने तरवं विप्रयस्व त्वभ्यं च शोभगमाजस्व तन्नो दुर्गे प्रचोदयात् ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री मातंगी राजस्वामदेवताभ्यो नमः अमोर మీద నీళ్ళు చల్లండి శుద్ధోదక స్నానం సమర్పయామి మళ్ళీ అమ్మవారికి నీళ్ళు చూపించి ప్లేట్ వదిలిపెట్టండి స్నానాంతరం శుద్ధ ఆచమనీయం సమర్పయామి वस्त्रं क्षुप्तिपाशामलां ज्येष्ठामलक्ष्मीनाशयाम्यहं वरदाय नमः मुखं पूजयामि शुभान्यर्मनासिकां पूजयामि कमलाक्षे नमः नेत्रे पूजयामि श्रीकाल्ये नमः श्री भगरूपिणे नमः भगाङ्गे नमः भगवान्ये नमः भगवताय नमः श्री भूमरूपाय नमः श्री भवानी महाकौशिक्ये नमः श्री कोशपूर्णाय नमः श्री कोशंगे नमः केशवरी प्रियामणे नमः श्री महाकर्णाय नमः श्रीकर्णाय नमः श्री कल्मषाय नमः श्री कपाल्ये नमः ओम श्री कपाल नमः श्री बुद्धाय नमः श्री बुद्धाय नमः महारूपाय नमः श्री महारूपाय नमः श्री महेश्य नमः श्री महोल्लासाय नमः श्री रासयंगाय नमः श्री क्षमाय नमः श्री लिंगाय नमः क्षेप्रामी नमः वृद्धाय नमः सर्वमुदाय नमः सर्वलोकंसाय नमः सप्तकोटि महामंत्राय नमः सर्वलोकसंसाय नमः सप्तकोटि महामंत्राय नमः सर्वक्षाय नमः सर्वानंदरिये नमः सर्वगदाय नमः सत्यस्वरूपाय नमः समाय नमः समसंवेद्याय नमः समविज्ञाय नमः सदाशिवाय नमः संकेतरसिकाय नमः सर्वकालरूपाय नमः चंद्रांगुदाय नमः सच्चिदानंदरूपिणे नमः कदम्बार्णीय नमः कमलाकांतसविताय नमः कटाक्षोदनोदराय नमः कटाक्षमेश्वराय नमः कल्याणी नमः कौणसेवाय नमः कल्याणवासी नमः कांताय नमः कंद्रजन्ये नमः ओम श्रीमात्रे नमः ओम ब्रह्मणे नमः सावित्रे नमः वास्तुपुरुषाय नमः ब्रह्मणे नमः नागमात्रे नमः विष्णवे नमः लक्ष्मी नमः अच्युताय नमः विष्णवे नमः रुद्राय नमः गौर्ये नमः शोभनाय नमः महेश्वर्ये इंद्राय नमः इंद्राय नमः आनन्दाय नमः विद्ये नमः सूर्याय नमः शौर्याय नमः भूत्ये नमः मंगलाय नमः गणपतये नमः सिद्धाय नमः बुद्धये नमः विद्यान्ये नमः धर्मराय नमः शक्ष्ये नमः आञ्जनाय नमः क्रूराय नमः नागराजाय नमः वज्रन्याय नमः वज्रन्ये नमः महावज्रन्ये नमः मंगलाय नमः स्कन्दाय नमः सप्रियाय नमः सोमनाय नमः वायुवे नमः वायुप्रियाय नमः वायुवे नमः कौमार्याय नमः सोमाय नमः सोमप्रियाय नमः सौम्याय नमः
ओम सौम्याय नमः विजयाय नमः मंत्रकलशाय नमः वरुणाय नमः रणप्रियां वारुण्याय नमः बृहस्पतये नमः अष्टौषध्याय सुदमाय सुदाय नमः युधये नमः विद्योन्ये नमः वरदेवाय नमः दुर्गाय नमः आदित्याय नमः लक्ष्मीने नमः ओम शनिवाय नमः बृहस्पतये नमः होनवस्येन सावित्र्ये नमः शुक्रने गायत्र्ये नमः वस्तव्ये नमः सुदृढ़ाय नमः महेन्द्राय नमः कादम्बर्ये नमः ब्राह्मणे नमः महेश्वर्ये नमः गंगाय नमः गमनाय नमः धात्रे नमः विधात्रे नमः सूर्याय नमः शुक्राय नमः दिगंबराय नमः शतांगभैरवाय नमः चिच्चित्ये नमः सत्यम समर्पयामि प्रदक्षिणं पदे पदे पापं अन्यथा शरणमास्ति तमेव शरणं मम अस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर आत्मप्रदक्षिण नमस्कारं समर्पयामि। नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। प्रादपतये नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम गंगणपतये नमः स्वाहा। ओम गंगणपतये नमः स्वाहा। गंगणपतये नमः स्वाहा। ओम गंगणपतये नमः स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वर वरद सर्वजनं मे वशमानये स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गंगणपतये वर वरद सर्वजनं मे वशमानये स्वाहा। मुदाकारात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न ते तरातिभीकरं नवोदितार्कभास्वरं नमः सुरारिरिज्जरं नतादितापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेदरोदरं वरं वरे भवक्तमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमाजरं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनुञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्
నితాంతకాంతిదంతకాంతిమంతకాంతకాత్మజం అచించరూపమంత్రహీనమంతరాయ గృంతరం హృదంతరే నిరంతరం వసంతమేవ యోగినాం తమేకదంతమేవ తం చింతయామి సంతతం మహాగణేశ పంచరత్నమాధరేణ్యోన్వహం ప్రబల్పతి ప్రభాతికే హుతిస్వరం గణేశ్వరం అరోగతామశోషితాం సుసాహినీం సుపుత్రతాం సమాహితాయిరష్టభూతిమభ్యుపైతి శోచరాత్ జయ గణేశ జయ గణేశ జయ గణేశ పాహి మాం జయ గణేశ జయ గణేశ జయ గణేశ రక్ష మాం జయ గణేశ పాహి మాం జయ గణేశ రక్ష మాం జయ గణేశ పాహి మాం జయ గణేశ రక్ష మాం జయ బలో గణేశ్ మహారాజ్ की जय आवेशय आम हसो मम यजमानस्य हृदये चिरं तिष्ठ तिष्ठ हुं फट् स्वाहा ऐं ह्रीं श्री ऐं क्लीं सौः ओं नमो भगवते श्रीमातङ्गीश्वरी हे मयि ज्वल ज्वल प्रज्वल प्रज्वल साध्यं साधे साधे रक्ष रक्ष सर्वदुष्टेभ्यो हुं फट् स्वाहा दयमान दीर्घनयन देशिक रूपेण दर्शनाभ्युदयां वामकुच निहित वीणां वरदा संगीत मातृकां वन्दे स्वाहा माणिक्य वीणां पालायन्तीं मदालसा मञ्जुलवाग्विलासा माहेन्द्रनीलद्युति कोमलाङ्गीं मातङ्ग कन्या मनसा स्मरामि स्वाहा ऐं नमः उच्चिष्टचाण्डाली मातङ्गी सर्वजनवसङ्करी स्वाहा ऐं नमः उच्चिष्टचाण्डाली मातङ्गी सर्वजनवसङ्करी स्वाहा नीलग्रीवासितिकण्ठादिवगुं रुद्रावस्थिताः तेषाकं सहस्रयोजनेव धन्वाद्रिमध्ये स्वाहा नीलग्रीवाविलोहिताः तेषाकं सहस्रयोजनेव धन्वाद्रिमध्ये स्वाहा अन्ये नामधिपदेव शिखासक्कवर्धिनः तेषाकं सहस्रयोजनेव धन्वाद्रिमध्ये स्वाहा तेषाकं सहस्रयोजनेव धन्वाद्रिमध्ये स्वाहा हे पदाम्बरशैलप्रदायुविधः तेषाकं सहस्रयोजनेव धन्वाद्रिमध्ये स्वाहा सप्तास्यासन् परिधयः त्रिसप्तशमिदः कृताः देवादित्यैर्धन्वानाः अपर्धं पुरुषं प्रशंसाः यज्ञात् सर्वहुतः अजस्सामायज्ञिरे छन्दागुंसज्ञिरे तस्मादो यजुस्तस्माजायत स्वाहा ब्राह्मणोऽस्य मगमासीत् बाहुरायज्ञकृतः गौरूतस्य प्रेष्यः वद्भ्यागुं शूद्रो अजायत स्वाहा चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुर्जायत स्वाहा ओं गणपतये नमः स्वाहा ओं शुद्ध्यै स्वाहा ओं बुद्ध्यै स्वाहा ओं विघ्नहारिण्यै स्वाहा ओं धर्मराजायै स्वाहा ओं प्राक्सान्धायै स्वाहा ओं अंजनायै स्वाहा ओं क्रूरायै स्वाहा ओं नागराजाय स्वाहा ओं मध्यसन्ध्यायै स्वाहा ओं पद्मिन्यै स्वाहा ओं महापद्मिन्यै स्वाहा ओं मंगरायै स्वाहा ओं स्कंदायै स्वाहा ओं स्कंदप्रियायै स्वाहा ओं पश्चिमसन्ध्यायै स्वाहा ओं वायवे स्वाहा ओं वायुप्रियायै स्वाहा ओं कराल्यै स्वाहा ओं कौशिक्यै स्वाहा ओं यक्षिण्यै स्वाहा ओं भक्षिण्यै स्वाहा ओं वीरकौमार्यै स्वाहा ओं मंत्रवाहिन्यै स्वाहा ओं विशालायै स्वाहा ओं कारमुख्यै स्वाहा ओं व्याघ्रै स्वाहा भगवत्यासमुदया वामवस्तिरातके भो वरुणः इमं बलिं भुक्ष्म अध्वरं रक्ष यजमानस्य शान्तिकर्ता पुष्टिकर्ता पुष्टिकर्ता वृद्धिकर्ता कल्याणकर्ता आरोग्यकर्ता अनेन बलिप्रदानेन अग्निः प्रीयताम् इन्द्रः प्रीयताम् दम्बलिमिच्छन्तो विधस्य प्रेष्याः पुष्पदे प्रयाणि हिस्मान् स्वावेशो अनमीवो भवानः यद्वेमहे प्रतिदन्नो दिहस्वशन्न एधि द्विपदे सञ्जलिष्पदे स्वाहा पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा
अदोऽध्यायागुस्य पूरुषः तस्माज्जाता अजावयः यत्पुरुषं विदधुः ॐ एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्टौ नव दश एकादश द्वादश इत्याज्यं गृहीत्वा तिष्ठन्नु समिधः सप्तजिह्वा सप्तहृदय सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा इन्द्र सप्तयो नीरापुणस्व कृतेन स्वाहा प्राकारामार्द्वान्दलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्ताम् इहोपह्वये श्रियौ अष्टेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुद्विभासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहो अभूतिमसमृद्धिं च सर्वाणि नुद मे गृहात् गन्धद्वारान् दुरादर्श्यान् नित्यपुष्टाङ्गरीशिनीम् ईश्वरीकं सर्वभूतानां तामिहोपह्वये श्रियौ श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनागं रूपमन्नः समयः शीर्षयताञ्यशः कर्दमेन प्रजा भूता मे सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्याभिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानहो यशुचिः प्रयतो भूत्वा जुहुयादाभ्यमन्वहो सञ्जय सञ्च श्रीकामः सततं जपेत् आनन्दः कर्तमश्चैवाचिक्लीत इति विश्रुताः श्रयस्ते तयः पुत्रा स्वयं श्रीरेव देवता पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहो अश्वदायि च गोदायि धनधायि महाधने धनं मे धृदां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तस्वाजा विगोरधौ प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमेश्वरीं ముంచంత్వగం హస స్వాహ అందరూ చప్పట్లు కొట్టాలమ్మా నాహుతిముత్తమాంజుహోతి సర్వం వై పూర్ణాహుతి सर्वमेवाप्नोति अदोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति स्वाहा पंचमे वैष्णवे वृंचमे कावस्तमे कावस्तमे सोमरसस्तमे भद्रंचमे श्रेष्ठमे वसस्तमे यशस्तमे भगस्तमे द्रवणंचमे अंताचमे सप्ताचमे मे स्वाहा जय जय शंकर हर हर शंकर जय जय शंकर हर हर शंकर जय जय शंकर हर हर शंकर हर हर शंकर जय जय शंकर हर हर शंकर जय जय शंकर हर हर शंकर शंकर हर हर शंकर जय जय शंकर हर हर शंकर माता महाराज्ञी की जय। ओम वसोर्धारा अंजुहोति वसोर्मेधारा सिद्धिया एषा हूयते धारा अंजुहोति वसोर्मेधारा सिद्धिवा एषा हूयते कृतस्य वा अमुष्मिन् लोके बिन्वमानोपतिष्ठित आद्येन जुहोति तेजो वा आद्यन्ते जो वसोर्धारा तेजसेवास्मै तेजो वरुन्धे तो कामा वै वसोर्धारा कामानेवावरुन्धे पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः జగదేవి రామ
नमः अर्धेन सत्यमृतावापायन्षजन्मानसुजयपावकाः अग्निश्रीर्वर्धमश्रुतिर्विप्रश्रुतिः कविः सुधीरोजधाहुतः उदग्ने सुयस्तवशुक्लार्थानन्दैरते तव ज्योतिर्गुस्सर्चयः एतोऽमृतं सवाः शुद्धं शुद्धेन साम्ना शुद्धाशीर्वाद्भवतु इन्द्रः शुद्धो नागहि शुद्धः शुद्धाभिरोधिभिः शुद्धो निर्निधाय इन्द्रः शुद्धो हिनो हरयो शुद्धो रत्नानि दाशुषे शुद्धो वृत्राणि दिग्धसे देवतास्ताः सर्वा वेदविदः ब्राह्मणे वसन्ते तस्मात् यस्येवं विदिशो अग्निहोत्रं जुह्वति योजेनमेवं वेद मम आज्ञेवच्चामि हवेश्वस्तवयन्तेन्धानास्तनुवं वशेवा चन्द्र सूर्याग्नि सर्वाभां श्री महालक्ष्मीरुपास्महे